अश्वस्य भूषणं वेगो मत्तं स्याद् गजभूषणं चातुर्यं भूषणं नार्या उद्योगो नरभूषणं अयि दर्शन निपुणाः तन्नैपुण्याभिलाषुकाश्च दृष्टिसम्भ्रमपारङ्गताः दर्शनप्रियाः प्रियाः नो दर्शकाः संस्कृतं श्रोतुमपि समुत्कण्ठिताः संस्कृतस्तुतिसंलीनाः स्वस्ति श्रुतिकर्म प्रवीणाः प्रियाः प्रेक्षकाः इयमहं सत्यप्रिया नारायणदत्तसहकृता संस्तौमि भवतः सर्वान् सत्यप्रिये सुवेग संधारणं स्वाभिमान संस्थापनं बुद्धिवैषद्यं अथ उद्योग प्राशस्त्यं नूनं एकैकमपि इदं गुणजातं विद्यते सर्वथा संप्रेरकं उचितमुक्तं यतः केवलं गुणवैविध्यज्ञानं एव नावगम्यते वरम् आम् वास्तविकः सत्यप्रियः सज्जनः एव जानीयात् स्वहृदये यत् बहुधा अवगुणाभिज्ञानं तदभिज्ञापनमपि संसिध्यते सर्वथा सुभद्रताकारकम् अत एव मधुरभाषणस्वभावं परित्यज्य हितकरं सत्यमेव सत्यम् इति न साधारणाः अपि तु असाधारणाः राजानः अपि सुभाष्य अवबोध्यन्ते स्म अतिमानोतिवादश्च तथा त्यागो नराधिप क्रोधश्चात्मविधेत्साच मित्रद्रोहश्च तानि षट् एत एवासयस्तीक्ष्णाः कृन्तन्त्यायुंषि देहिनाम् एतानि मानवान् घ्नन्ति न मृत्युर्भद्रमस्तु ते राजन् आपका कल्याण हो अत्यंत अभिमान अधिक बोलना त्याग का अभाव क्रोध अपना ही पेट पालने की चिंता और मित्रद्रोह ये छह तीखी तलवारें देहधारियों की आयु को काटती हैं ये ही मनुष्य का वध करती हैं मृत्यु नहीं bloated ego garrulousness selfishness anger concern only about one's own sustenance and treachery these are the six swords that cut one's age short they are the real killers not death साधु सर्वं तत्रापि आत्मविधित्सायाः अर्थात् स्वहित साधनस्य एव संपादन विरहिता नूनं सर्वगुण संसाधिका ईदृशमेव गुणाधारं आत्मसात्कृत्य दर्शयामः वयं प्रतिसप्ताहं तदपेक्षया एव प्रवाहप्रियान् दर्शकान् अद्यतनीकृताः इमाः प्रवाहिवार्ताः प्रधानमंत्री नरेंद्र मोदी एक विंशत्यधिक द्विसहस्रतम वर्षीयं इंडिया टॉय फेयर इति क्रीडनक मेलकं उद्घाटयत् अशेष देशस्य क्रीडनक निर्मातृभिः समं संभाषणावसरे प्रधानमंत्री अवादीत् यत् क्रीडनकोद्योगः आत्मनिर्भर भारत दृष्टिं विकासयति असम पश्चिम बंगाल तमिलनाडु पुदुच्चेरी केरलेषु जाता विधानसभा निर्वाचन तिथि घोषणा पश्चिम बंगाले अष्टसु चरणेषु असमे चरणत्रये अन्येषु च प्रदेशेषु एकस्मिन् चरणे मतदानानि भविष्यन्ति मतगणना मे मासस्य द्वितीये दिनांके भविष्यति केन्द्रीय पर्यावरण मंत्री प्रकाश जावडेकरः संयुक्त राष्ट्र सुरक्षा परिषदि ऋतुदशा परिवर्तनम् अभिलक्ष्य चर्चावधौ ऐदं प्राथम्येन संस्कृतेन समबोधयत् श्री जावडेकरः परिचर्चायाः शुभारम्भं शुक्ल यजुर्वेदस्य मन्त्रिणा अकरोत् द्रौहुं शान्ति अंतरिक्षम शांति पृथ्वी शांति आपा शांति औषधय शांति वनस्पतिय शांति विश्वदेवा शांति ब्रह्मम शांति भारत पाकिस्तानयोः मध्ये सीमा विषयक शांति सहमतिः उभयोः देशयोः मध्ये त्र्यधिक द्विसहस्रतमे वर्षे संघर्ष विरामस्य पुनः प्रवर्तनाय जाता सहमतिः भाजपा दलाध्यक्षः जगत प्रकाश नड्डा पश्चिम बंगाले लोखो सोनार बांग्ला घोषणा पत्र क्राउड सोर्सिंग इति कार्यक्रमं आरब्धवान् एतत् कार्यक्रमान्तर्गतं प्राप्त परामर्शानुसारी भाजपा दलं स्वीयं घोषणा पत्रं निर्मास्यति
ब्रिटेन न्यायालयः पंजाब नेशनल बैंक प्रवञ्चना प्रकरण सन्दर्भे पलायित व्यापारिणं नीरव मोदिनं भारताय प्रत्यर्पयितुम् आदिशत्। न्यायालयेन उक्तं यत् नीरव मोदिनं विरुध्य प्रथमतया प्रवञ्चना धनशोधन प्रकरणाभियोगः प्रवर्तिष्यति। मार्च मासस्य प्रथम दिनांकात् भविष्यति अशेष देशे सूच्यौषधाभियानस्य अग्रिमचरणारम्भः। षष्टि वर्षाधिक वयोवर्गस्य नागरिकेभ्यः गंभीरतया रुग्णेभ्यः पञ्चचत्वारिंशत् वर्षाधिक वयोवर्गीय जनेभ्यश्च प्रदास्यते सूच्यौषधम् अस्मिन् चरणे। सूच्यौषधविदं शासकीय केन्द्रेषु पूर्णतः निःशुल्कं, शासकीयतर चिकित्सालयेषु च सशुल्कं भविष्यति। क्षणशः कणशश्चैव विद्यामर्थं च चिन्तयेत् इति सुवचनं मनसि निधाय उज्जयिनीवास्तव्या 80 वर्षीया शशिकला रावलः संस्कृतभाषायां शोधकार्यं विधाय विद्यावारिध्युपाधिम् अध्यगच्छत्। राज्यपालपदारूढा आनन्दीबेन पटेलः एकस्मिन् समारोहे अस्यै उपाधिम् अयच्छत्। विश्वस्वास्थ्यसङ्घटनेन अखिलेऽपि विश्वे कोरोना सूच्यौषधम् उपपादयितुं प्रधानमन्त्री नरेन्द्रमोदी प्रशंसितः। संघटनेन उक्तं यत् महामारीकाले सम्पादित कार्येभ्यः भारत प्रशासनं गर्वम् अनुभवेत्। कोरोना महामारीकाले वस्तुजातापूर्ति न स्यात् कथमपि प्रबाधिता इत्येतदर्थम् अमेरिकादेशीयेन राष्ट्रपतिना जो बाइडेनेन वैश्विकापूर्तिशृङ्खलायाः समीक्षापरकं कार्यकार्यादेशपत्रमेकं हस्ताक्षरैः प्रमाणीकृतम्। भारतेन अहमदाबादे तृतीयायां क्रिकेट निकषस्पर्धायां इंग्लैण्डं 10 क्रीडकैः पराजितम्। अक्षरपटेलेन एतन्निकषस्पर्धायाम् 11 क्रीडकाः बहिः प्रेषिताः। इत्थं भारतेन लॉर्ड्स क्रीडाङ्गणे आयोजयिष्यमाणे विश्वनिकषनायकस्पर्धामालिकायाः निर्णायकद्वन्द्वेऽपि स्थानम् अवाप्तुं भूयोऽप्येकः पदक्रमः विहितः। नारायणदत्त, प्रवाहमयी भारतीया ननु संस्कृतिरस्मदीया। अत्र सततप्रवाहं तु अभिवर्धितवन्तः नैके नृपतयः, परं तस्मिन् प्रवाहविशेषे ये संयोजितवन्तः अजेयं भारतीयसंस्कृतिसूत्रं, तेषु अन्यतमः ननु 17th शताब्दीकः एकः एव अधिपतिः, स च सङ्कीर्त्यते छत्रपतिः। प्रियदर्शकाः, येन आसीद् रक्षिता सनातनी तदानीन्तनी हि संस्कृतिः, तं सादरं सश्रद्धञ्च संस्मर्य प्रस्तुमः इमं छत्रपतेः शिवाजीवर्यस्य अद्वितीयताख्यापकं वृत्तविशेषम्। ररक्ष वेदान् अखिलोत्तरापथे, चकास्तिकान्त्या विजयी नृपः कलौ, निहत्य दुष्टान् निगमांश्च वर्चसा, शिवो हयग्रीव इवो जहारः। भारतस्य दिव्यसूनोः गाथाख्यापकः, दिव्यसानुकृतश्लोकोऽयं ख्यापयति शिवाजी संसारितां सनातनीं दिव्यताम्। येन रक्षितासीत् 17th शताब्द्यां सनातनी तात्कालिकी च संस्कृतिः, असौ प्रोच्यते सुनियोजितमन्त्रतोऽपि अधिकः इव एव स्वयम् अभिमन्त्रितः महान् नृपतिः छत्रपतिः। असौ तात्कालिकः एकाधिपतिः सनातनधर्मं संरक्षितुं शस्त्रशास्त्रसमन्वयपूर्वकं स्वयं छत्रत्वं चारोपयन् प्रकीर्तितो भूतः छत्रपतिशिवाजी महाराजरूपेण। तेन तात्कालिक्याः प्राशासनिकभारसीभाषायाः प्रबलेऽपि प्रभावकाले संस्कृतविदुषा रघुनाथ हनुमन्ते इत्येतेन विनिर्मितः राजव्यवहारकोशः आसीत् स्वीये सकलेऽपि साम्राज्ये सुप्रयुक्तः सुप्रयोजितश्चापि। अत एव पन्तप्रधान अमात्य सचिव मन्त्री सेनापते सुमन्त न्यायाधीश पण्डितरावदानाध्यक्ष इत्येतानि आसन् संस्कृतप्रभावितानि नामानि भारसीभाषिकशब्दस्थाने तेन प्रचालितानि, यानि अधुनापि मराठीभाषायां सन्ति प्रचलितप्रायाणि। प्रतिपश्चन्द्रलेखीव वरदिर्विष्णु विश्ववन्दिता सहस्रनोः स्वेषा भद्राः मुद्राय राजते। छत्रपति शिवाजी महाराज की ये संस्कृत भाषा में राजमुद्रा। उनके समय पूरे देश में प्रशासकीय कामकाज फारसी भाषा में हुआ करते थे। ये उनकी महानता का प्रतीक है कि उन्होंने फारसी शब्दों की जगह संस्कृत या संस्कृत मूल शब्दों का प्रयोग शुरू किया।
वस्तुतः मुगल साम्राज्यादिभिरुद्धां कथमिव राजोन्मुखां सनातनीमपि संस्कृतिं संरक्ष्य येन तत्पदं पुनर्गौरवं प्रतिप्रापितं तेन युद्धकलायां परमप्रवीणेन शिवाजिना एव शिक्षिताः सर्वे यत् प्रबले बिभत्सेप युद्धे सैन्यानाम् अल्पसंघत्यापि समन्वितदलं शक्नोति निरर्गलं परमप्रभावकं च विजयमवाप्तुम् एतत् समुद्घोषपूर्वकम्। त्वत्कण्ठकुण्ड सुसञ्चितं हालाहलं परमाद्भुतं वमतीक्ष्णशस्त्राग्रेषु नो हर हर महादेव। सापेक्षनीतिसमन्वितेन शिवाजीवर्येण तु सकलाततायी शक्तिविरुद्धं समग्रयुद्धं विधातुं रहस्यक्रमिकं निगूढमपि युद्धम् अद्भुतकूटनीतिपुरस्सरं बहुधा सम्पादितम्। स्वराज्य संस्थापनार्थाय धर्म संस्थापनार्थाय नैकविध नीतिषु तेन श्रीकृष्णस्यापि नीतिः अनुसृता इति दृश्यते। श्रीकृष्णेन यावत् शक्यं सेनाभिः सह युद्धं परिहृतं प्रत्युत साक्षात् शत्रुरेव हतः। तथैव शिवाजी महाराजेन अफजल खानः हतः, शास्ता खानः प्रहृतः। श्रीकृष्णः बहूनि रूपाणि धारयित्वा स्वशत्रून् छलयति स्म, तथैव शिवाजी महाराजः अपि। न्यून संख्या युधादि सहकृतमपि औदकं सिंह दुर्गं प्रचंड सुवर्ण दुर्गादिकं च शिवाजी सैन्यदलं संरक्षितवत्। तदीयायाः नौ सैन्य व्यवस्थायास्तु अद्वितीयतां तात्कालिकाः आंग्लेयाः पुर्तगालीयादयः अपि भृशं स्वीकृतवन्तः। न्याय कर विदेशादि व्यवस्थासु अपि संस्कृत सुप्रभावः तदीये शासनकाले दरी द्रष्टुं शक्यते स्म। किमधिकं मूडीनामधेयायां कूटलिप्यामपि संस्कृतसु प्रभावः संस्कृतविद्वद्भिरेव शक्यते समवगन्तुम्। छत्रपति शिवाजी धर्माधारेण न कदाचिदपि कमपि प्रपीडितवान्। तेन तु सेनापत्यादि मुख्यकार्यनिर्वहणे नैके उज्बेक तुर्कादयः मुस्लिमजनाः अपि आसन् सुनियोजिताः इति तु अन्यदपि महत्त्वसंभृतं तथ्यान्तरम्। वस्तुतस्तु मुकुटमणिं महाराष्ट्राणां भूषणं भटानां निधिं नीतीनां कुलभवनं कौशलानां पारावारं परमोत्साहिनां धर्माग्रहग्रहग्रहिलं शिवमिव धृतावतारं छत्रपतिरूपं सनातनैकाधिपतिं वीरं शिवाजीवर्यं प्रत्यहमेव संस्मरेत् प्रत्येकमपि भारतीयम्। नारायणदत्तमिश्रविहितं वार्तावलिवृत्तं डीडी न्यूज। सम्यक्। प्रतिपच्चन्द्रलेखा इव वर्धिष्णुस्तु सदैव सिद्धेत् शिवाजी महाराजस्य यशोराशिः। शिवाजीवर्य विहितं सलीलं परं परमं शौर्यपरं समग्रमपि सुकृत्यं प्रतिभारतीयं सदैव संस्मरेत्। सलीलं सुकृत्य सम्पादनं तु नारायणदत्त भवति सुकरं संस्कृतं समुपयुज्यापि। तद्यथा वाराणस्याम् अजस्रं समायोजितायां क्रिकेट् क्रीडा प्रतियोगितायां पुनर्भूतं जीवद्विवरणम् अत्र प्रमाणम्। कथं नहि, दर्शकाः न वर्तते एकमपि जीवनविवृति क्षेत्रं यदीयं न शक्येत जीवद्विवरणं, तर्हि निभालयतु पुनः क्रिकेट् क्रीडायाः संस्कृतविवरणपरं संक्षिप्तविवरणम् इदम्। संस्कृतच्छात्राः ये वटुकाः इति नाम्ना कथ्यन्ते, यैः करांशुकधौतवस्त्राणि च धृतानि, हस्ते क्रिकेट् क्रीडायाः कन्दुकं वेल्लकं च वर्तते। आयोजनमस्ति सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य क्रीडाङ्गणे क्रिकेट् क्रीडायाः। स्पर्धायां पणकं विजित्य अन्ताराष्ट्रियचन्द्रमौलिसमित्या निर्धारिताष्ट कन्दुकक्षेपचक्रेषु क्रीडकद्वयहानि पुरस्सरं सप्तसप्तति धावनाङ्काः समर्जिताः। प्रत्युत्तरे ब्रह्मवेदविद्यालयदलं क्रीडकचतुष्टयहानि पुरस्सरं केवलं द्विसप्तति धावनाङ्कान् एव समर्जयितुम् अभवत् शक्तम्। एषाया कन्दुकक्रीडा क्रिकेट् क्रीडा इति नाम्ना इदानीं प्रसिद्धा अस्ति।
तस्याः प्रतिवर्षम् आयोजनम् अस्माभिः स्वसम्बद्ध शास्त्रार्थ महाविद्यालय माध्यमेन क्रियते। तेन छात्राणां सर्वविधः अभ्युदयः भवति, शारीरिकस्वास्थ्यमेव मानसिकस्वास्थ्यमपि प्राप्यते। संस्कृतछात्राः एतादृशम् अनुभवं मा कुर्वन्तु यत् अहं दीनहीनोऽस्मि। ते उत्सुकाः भवन्ति, ते ये यथा वेद पाठने व्याकरण पठने ते समर्थाः, ते क्रीडा क्षेत्रेपि समर्थाः सन्ति इत्येव ज्ञापयन्ति ते एते छात्राः। प्रतियोगितायाम् अस्यां क्रीडित्वा वटुकाः अतीवोत्साहिताः प्रतीयन्ते। तेषां मतमस्ति वयं संस्कृताध्ययनेन सहैव क्रिकेट् स्पर्धायामपि करांशुकं धौतवस्त्राणि च धृत्वा स्वीय प्रतिभाम् आभासयितुं शक्नुमः। संस्कृतभाषायाः क्रिकेट् स्पर्धायाः प्रमुखः प्रभावः अस्ति संस्कृतभाषायाः विकासः। संस्कृतछात्रस्य क्रमरूपेण उत्साहवर्धनं सञ्जातः, ते छात्रस्य सम्मार्गं भवति, उत्तीर्णा जाताः, अस्मत् मानवर्धनं वर्तते, अस्मत् छात्राः उत्साहवर्धनं भवति। अस्माकं सर्वेषां वाराणस्याः बहुविद्यालयाः अत्र समागताः भवन्ति। वयं सर्वेपि बालकाः ब्रह्मवेदविद्यालयस्य स्मः। मम छात्र वेद विद्याङ्गम् अस्ति, मम क्रिकेट् अति प्रेम रुचि अस्ति। ईदृक् प्रतिस्पर्धानाम् आयोजनं नित्यं संस्कृतविकासाय भूयात्। वार्तावलिवृत्तं डिडि न्यूस्। शोभनम् अद्य वार्तावल्यां शौर्यख्यापिनी प्रशस्ता वचनावली अथ जीवद्विवरणपरा संस्कृतस्य जीवद्गीतिरपि गीतङ्गता। अधुना सक्रमं गीतं सङ्गीतमेव किञ्चित् अपेक्षते। एतदर्थम् अधुना दर्शकानां चित्ताह्लादनाय अत्र संस्कृतसङ्गीतात्मकः लघुप्रक्रमः एकः विन्यस्यते। संस्कृतप्रेमिणो दर्शकाः, अद्य विद्यालयीयछात्रैः प्रस्तुतेषु सुमधुरसंस्कृतगीतेषु भवन्तः नूनं वार्तावल्याः पुनं पुनर्जागरितां संस्कृतसङ्गीतपरम्पराम् अपि अनुभवेयुः। I will explain a shloka as part of the Gita challenge. Dambhu darpu bhimanascha krodhav parushyamevacha atnyanam cha bhichatasya partha sampadamasurim मोदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकं अनायकैकनायकं विनाशिते भदेत्यकं नताशुभाशुनाशकं नमामितं विनायकं शुभं कुरु त्वं कल्याणं आरोग्यं धनसंपदः दुष्टबुद्धि विनाशाय दीपज्योते नमोस्तुते शक्तिसमृतं युक्तिसमृतं शक्तियुक्तिसमृतं भवतु भारतं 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 भवतु भारतं भविता शान्तिः सर्वत्र एकदिने ॐ मनसि विश्वासः पुनः विश्वासः मे मनसि विश्वासः एकदिने मनोबुद्ध्यहङ्कार चित्तानि नाहं न च श्रोत्र जिह्वे न च घ्राणनेत्रे न च व्योम भूमि न तेजो न वायु चिदानन्दरूपः
शिवोहम शिवोहम भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयं मृत्यासुरं विशालं प्रकामं सरित्तारहारैललामन्निकामं हिमाद्रीललाटे पदे चैव सिन्धु प्रियं भारतं सर्वथा दर्शनीयं प्रियं भारतं सर्वथा दर्शनीयम् सुमधुरं सर्वं मन्ये यत् समौनस्वभावं संगीतश्रवणम् अकारणमपि च तं समाह्लादयति नारायणदत्त मौनस्वभावः तु प्रशंसार्हः अविवादात्मकोऽपि परं ते भावाः कथं लुप्येरन् ये नयनद्वये आच्छादयन्ति बहुधा वृष्टिपरमेव मेघसमूहम् एतत्तु अवगच्छेयुः सुहृदः सहृदयाः एव वा अयि दर्शकाः भवद्भिः स्मृतं न वा यदयं दिवसोऽस्ति गीतानुवादस्पर्धायाः निर्णयस्य नैनु मे बदराछाये एतस्य हृदयोद्वेलकस्य अतीव कर्णप्रियस्य गीतस्य यथाशुद्धं पुनरनुवादं विधाय विजयते पुनरपि अद्य ओडिशावास्तव्यः डाक्टर् हरेकृष्ण मेहरः शुभाशंसनानि सन्तु महोदय प्रियदर्शकाः एतदेव अनूदितं गीतं स्वसुमधुरस्वरम् उपयुज्य आवर्जयति चेतांसि या सा विद्यते मुम्बईवास्तव्या साधना काकत्करः चपलावदीप्ता हन्त कान्त हे स्थितो मामस्यां कुरु कण्ठलग्नां नेत्रे वै मुदिरो व्याप्तः अहो शब्द संस्थापन माधुर्यं तदुच्चारणगतं भावख्यापनं च अतः पुनराविष्कुर्मः गीतानुवादकं गायिकां च प्रति हृदा नः भूयो भूयः वर्धापनम् अयि दर्शकाः सम्प्रति भवन्तु सिद्धाः गीतानुवादस्पर्धायाम् इदम् अभिनवं गीतं ज्ञातुम् खोया खोया खुला आसमान आँखों में सारी रात जाएगी तुमको भी कैसे नींद आएगी ओ खोया खोया चांद एतद् नवम गीतम अनूद्य प्रेषयन्तु भवन्तः भवत्योपि अग्रिम मासस्य अर्थात मार्च मासस्य अष्टमं दिनांकं यावत् अस्मदीयं जीमेल संकेतं उपयुज्य ततश्च विजेतृनिर्णयः विधास्यते अग्रिमे एव मासिके त्रयोदशे दिनाङ्के प्रियाः प्रेक्षकाः भवदीयाः प्रतिक्रियाः अवाप्य सदैव आप्यते उत्प्रेरणम् इति तु दृढं जानन्तु परम् अर्धहोरावधिके कालिके कार्यक्रमे प्रायशः अनुभूयते एव समयाभावः अत एव ताः भवत्प्रेषिताः परामर्शपराः चिन्ताश्च न दर्शयितुं पार्यते अस्माभिः सर्वथा सत्यं परिपश्यतु इदानीमपि
तन्निर्धारितेन अर्धहोरावधिना सम्भूताः सम्प्रति सुबद्धप्रायाः वयम्। तर्हि अयि प्रेक्षकाः, अनुज्ञापनीयाः वयं भवद्भिः सर्वैः पुनरागमनाय नूतनाङ्कस्य प्रस्तुतये। तावत् चिरकालं यावत् जायन्तां चिरन्तनभारतीयसंस्कृतेः संसेवकाः। पक्षविपक्षविषयवैविध्यं च भावयन्तां याथातथ्येन भूत्वा सम्प्रेरकाः। नमो नमः। अस्म्यहं प्रेमोन्मत्ता स्वप्ननां रागी चाहं प्रेमोन्मत्ता। अस्म्यहं प्रेमोन्मत्ता स्वप्ननां रागी चाहं गतजन्मतोऽहं नेत्रे